स्वामी यत्र योगेश्वर कृष्ण यत्र भागवतनुत्तरः तत्र श्री विजयोर्भूति ध्रुवानी अनन्या चिन्तयन् सोमा वेदनोपरिपासते तेषां नित्याभियुक्तानां योगक्षेमं ममाम्यहम् श्रुते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति येषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषां इन्दीवरस्यामो हृदयस्थो जनात्माय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ शङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अतोक्षजायै नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ भूपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः उत्तिष्ठन्तो भूतपिशाचाः ये ते भुङ्बारकाङ्गी तेषाम् अविरोधेन ब्रह्मकर्मसमारभे दैवी गायत्रीछन्दः प्राणायामविनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ माः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सर्वतरवरेण्यं भद्रो देवस्य धीमहि संवत्सराणां मध्ये यदौ सर्वधारिणां संवत्सरे दक्षिणायने शरदृतुवे कार्तीकमासे शुक्लपक्षे पञ्चम्यां शुभतिथौ वासरः इन्दुवासरयुक्तायां शुभनक्षत्रशुभयोग शुभचरण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः आत्रेयगोत्रोद्भवस्य हरिष्ठस्थानेषु तैप्रीं ओं नमः श्री गुरुदेवाय परमपुरुषाय सर्वदेवतावश्रीकराय सर्वारिष्टविनाशाय सर्वमन्त्रदोषच्छेदनाय त्रैलोक्यं वशमानये स्वाहा ऐं ह्रीं गुट्टेసి ఇద్దరు కుడికలు ఒకేసారి పెట్టండి లోపల కుడికలు हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो सर्वां निर्मुदमेघः द्वारां दुरादस्यां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां स्वामिहोपत्वये श्रियं मनसः कामभाकोतिं वाचस्सच्चभतीमहि पशूनागुं रूपमन्नस्य मयस्त्रीत्रयदान्यतः कर्दमेन प्रजा भूतामयि सम्भवगर्दनां श्रियं वाचय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह।